रुचिरा प्रथमो भागः षष्ठ वर्गाय संस्कृत पाठ्यपुस्तकम् प्रवाचकः पाठकोपनाम राजीव नयनः अष्टमः पाठः सूक्तिस्तबकः उद्यमेनिः सिद्ध्यन्ति कार्याणि न मनोरथैः नहि सुप्तस्य सिंहस्य प्रविशन्ति मुखे मृगाः उद्यमेनिः सिद्ध्यन्ति कार्याणि न मनोरथैः नहि सुप्तस्य सिंहस्य प्रविशन्ति मुखे मृगाः पुस्तके पठितः पाठः जीवने नैव साधितः किं भवेत् तेन पाठेन जीवने यो न सार्थकः पुस्तके पठितः पाठः जीवने नैव साधितः किं भवेत् तेन पाठेन जीवने यो न सार्थकः प्रियवाक्यप्रदानेन सर्वे तुष्यन्ति मानवाः तस्मात् प्रियं हि वक्तव्यं वचने का दरिद्रता प्रियवाक्यप्रदानेन सर्वे तुष्यन्ति मानवाः तस्मात् प्रियं हि वक्तव्यं वचने का दरिद्रता गच्छन् पीपीलको याति योजनानां शतान्यपि अगच्छन् वैनतेयोऽपि पदमेकं न गच्छति गच्छन् पीपीलको याति योजनानां शतान्यपि अगच्छन् वैनतेयोऽपि पदमेकं न गच्छति काकः कृष्णः पिकः कृष्णः को भेदः पिककाकयोः वसन्तसमये प्राप्ते काकः काकः पिकः पिकः काकः कृष्णः पिकः कृष्णः को भेदः पिककाकयोः वसन्तसमये प्राप्ते काकः काकः पिकः पिकः शब्दार्थः उद्यमेन परिश्रम से मनोरथैः मन की इच्छा से सिंहः शेर मृगाः हिरण पशु दरिद्रता दीनता कृपणता प्रिय वाक्य प्रदानेन प्रिय वचन बोलने से तुष्यन्ति संतुष्ट प्रसन्न होते हैं मानवाः मनुष्य तस्मात् इसलिए वक्तव्यम बोलना चाहिए वचने बोलने में साधितः उपयोग किया भवेत् होगा होना चाहिए सार्थकः अर्थपूर्ण प्रयोजन युक्त काकः कौवा कृष्णः काला पिकः कोयल पिक काकयोः कोयल और कौवे में प्राप्ते आने पर गच्छन जाता हुआ पिपीलकः नर चींटी याति जाता है योजनानाम चार कोसों का लगभग 12 किलोमीटर शतानी सौ अगच्छन नौ चलते हुए वैनतेय गरुड़